ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनं मे वशमो नय स्वाहा। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्यै ॐ नमः शिवाय। ॐ ॐ ॐ श्रीगुरुभ्यो नमः। मगलचल्ल वेणुगोपाल दत्तात्रेय स्वामिने ॐ शां हं जां ऐं ॐ प्रां धूं त्रं गं ॐ नमः शिवाय वेणुदत्तात्रेय नमः। ओम ऐं द्रौं प्लुं श्रीं वेणुदत्तलक्ष्मी देव्यै नमः। ओम ह्रीं रां विष्णुशक्तये कमलाल श्रीवेणुचक्रमा नमः। ओम पूर्णस्वर्ण कुंभकलशमा नमः। ओम श्रीमात्रे नमः। ओम श्रीमहोर्ललिताम्बा नमः। ओम लक्ष्मी नृसिंहस्वामिने नमः। श्री नृसिंहाष्टकम्। श्रीमदकलंक परिपूर्ण शिशिकोटि श्रीधर मनोहर सटापटल कांत पालय कृपालय भवाम्भुधि निमग्नम् दैत्यवर काल नरसिंह नरसिंह। श्रीमदकलंक परिपूर्ण शशिकोटि श्रीधर मनोहर सटापटल कांत पालय कृपालय भवाम्बुधि निमग्नम् दैत्यवर काल नरसिंह नरसिंह। पादकमलावनत पातकी जनानां पातक दवानल पतत्रिवरप्येतो भावन परायण भवार्ति हर हरया मां पाहि कृपयैव नरसिंह नरसिंह। तुंगनख पंक्ति दलितासुरवरासृ पंकनव कुंकुम विपंकिल महोरः पंडित निदान कमलालय नमस्ते पंकज निषण्ण नरसिंह नरसिंह। मौलिषु विभूषण विवामर वराणां योगी हृदयेषु च शिरस्सु निगमानां राजदरविन्दरुचिरं पदयुगन्ते देहि मम मूर्ति नरसिंह नरसिंह। वारिज विलोचन वदन्ति मदशायां क्लेशविवशीकृत समस्तकरणायां ये हि रमया सह शरण्यभिषदानां नादमधिरुह्य नरसिंह नरसिंह। हाटक किरीटवरहार वनमाला दार दार रशनामर्मकर कुण्डल मणीन्द्रैः भूषितमशेष निलयं तव वपुर्मे चेतसि चकासु नरसिंह नरसिंह। इंदुर विपावक विलोचन रमायाः मंदिर महाभुजल सद्वर रथांग सुंदर चिराय रमतां त्वयि मनो मे नंदित सुरेश नरसिंह नरसिंह। माधव मुकुंद मधुसूदन मुरारे वामन नृसिंह शरणं भवनतानां कामद गृणिन् निखिल कारण नयेयं कालममरेश नरसिंह नरसिंह। अष्टकमिदं सकल पातक भयग्रं कामदमशेषं कामदमशेष दुरितामय रिपुग्रं यः पठति सन्ततमशेष निलयन्ते गच्छति पदं स नरसिंह नरसिंह। इति नृसिंहाष्टकं सम्पूर्णम्। श्री नृसिंहाष्टकं రెండవ భాగం। ध्यायामि नारसिंहाख्यं ब्रह्मवेदान्तगोचरं नीलाम्रमाञ्च परपरिभूय कृपारसेन स्तम्भेन स्वशक्तिमनघां विनिधाय देवीं प्रह्लादरक्षणविदाय वती कृपाते श्रीनारसिंह परिपालय मां च भक्तम्। इंद्रादिदेव निकरस्य किरीटकोटि प्रत्युक्तरत्न प्रतिबिंबित पाद पद्मकल्पन्तकाल घनगर्जन तुल्यनाद श्रीनारसिंह परिपालय मां च भक्तम्।
प्रह्लादयीड्य प्रलयात्कसमानवक्त्रहुङ्कार निर्जित निशाचर बृन्दनाथ श्रीनारदादिमुनिसङ्घसुगीयमान श्रीनारसिंह परिपालय मां च भक्तम् रात्रिञ्च रात्रिजठरात् परिश्रंस्यमाना रक्तं निपीय परिकल्पितसान्त्रमाल विद्राविता किल सुरोग्रनुसिंहरूप श्रीनारसिंह परिपालय मां च भक्तम् योगेन्द्र योग परिरक्षक देव देव दीनार्तिहारि विभवागम गीयमान मां वीक्ष्य दीनमशरण्यगमगण्य दीशील दीनारसिंह परिपालय मां च भक्तम् प्रह्लाद शोक विनिवारण भद्रसिंह नक्तञ्चरेन्द्र मदकण्डन वीरसिंह इंद्रादिदेव जन सन्नुत पाद पद्म श्रीनारसिंह परिपालय मां च भक्तम् तापत्रयाब्धि परिशोषण बाणभग्ने ताराधिप प्रतिनिभानन दानवारे धीराजराज वरदाखिल लोकनाथ श्रीनारसिंह परिपालय मां च भक्तम् ज्ञानेन केचिदबलं च पदं भुजन्ते सुकर्म निकरेण परे च भक्त्या मुक्तिं गतः खलु जना कृपया मुरारे श्रीनारसिंह परिपालय मां च भक्तम् नमस्ते नारसिंहाय नमस्ते मधुवैरिणे नमस्ते पद्मनेत्राय नमस्ते दुःखहारिणे इति श्री नृसिंहाष्टकं 2వ భాగం संपूर्णम् ओम श्री नृसिंह स्तोत्रम् अद्य करिष्ये नमः। ब्रह्म उवाच नतोऽस्मनन्ताय दुरन्तशक्तये विचित्रवीर्याय पवित्रकर्मणे विश्वस्य सर्गस्थिति संयमान् गुणैश्वलीलया सन्धदते अव्ययात्मनि। श्रीरुद्र उवाच ओपकालो युगान्तस्ते सुरोल्पकः तत्सुतं पाह्युपसृतं भक्तं ते भक्तवत्सल। इंद्र उवाच प्रत्यानीताः परम भवता त्रायता न स्वभागाः दैत्याक्रान्तं हृदयकमलं तद्गृहं प्रत्यबोधि कालग्रस्तं कियदिदमहो नाथ शुश्रूषतां ते मुक्तिस्तेषां न हि बहुमता नारसिंहा परैक्यं ऋषयऊतुः त्वं न सप्तः न स्तपः परमत्त यदात्मतेजो येनेदमादिपुरुषात्मगतं ससद्य तद्विपल्युक्तममुनाद्य शरण्यपाल रक्षागृहीत वपुषा पुनरन्ममस्ताः पितरऊतुः शाब्दानिनोधि बुभुजे प्रसभं तनूजैः दत्तानि तीर्थसमयेऽप्यपि यत्तिलाम्बु तस्योदरान्नखविधीर्नवपाद्याच्चत् तस्मै नमो नुहरयेऽखिलधर्मगोप्त्रे सिद्धावुतुः यो नो गतिं योगसिद्धामसाधुरहो योगतपोबलेन नानादर्पं तं नखैर्निर्ददार तस्मै तुभ्यं प्रणतास्मो नृसिंह। विद्याधराऊतुः विद्यां प्रोदग्धारणयानुराधां न्यषेदज्ञो बलवीर्यतृप्तः स येन संख्ये पशुबद्धतस्तं माया नृसिंहं प्रणतात्मनित्यं। नागावूतुः येन पापेन रत्नानि श्रीरत्नानि घृतानि नः तद्वक्षः पाटनेनासां दत्तानन्दनमोऽस्तु ते। मनवूतुः
मनवो वयं तव निदेशकारिणो दितिजेन देव परिभूतसेतवः भवता खलः स उपसंहृतः प्रभो करवामते किंकरान् प्रजापतयो ऊचुः प्रजेशा वयन्ते परेशाभिसृष्टा नयेन प्रजा वै सृजामो निषिद्धाः स एष त्वया भिन्नवक्षानुशीते जगन्मङ्गलं सत्त्वमूर्तेऽवतारः गन्धर्व ऊचुः वयं विभूते नटनाट्यगायका येनात्मसाधिसाधीर्यबलौजसा कृता स एष नीतो भवता दशामि मां विमुत्पार्थस्थः कुशलाय कल्पते चारणावुतुः चारणावुतुः हरे तवाङ्घ्रिपङ्कजं भवापवर्गमाश्रितं तः यदेव साधुहृत्ययस्त्वया सुरः समापितः यत्रावुतुः वयमनुचरमुख्याः कर्मविस्ते मनोज्ञै स्थाहि इह इति सुतेन प्रापिता वाहकत्वं स तु जनपरितापं तत्कृतं जानता ते नरहर उपनीत पंचतां पंचविंशः किं पुरुषावुतुः वयं किं पुरुषास्त्वं तु महापुरुष ईश्वरः अयं कुपुरुषो नष्टोऽधिकृतः साधुभिर्यथा वैतरिकवुतुः नभा सभासु सत्रेषु तवामलं यशो हित्वा सपर्यां महतीं लभामहे यस्तां वनैषीदृशमेष दुर्जनो दिष्ट्या हतस्ते भगवन्यधामयः किन्नरावुतुः वयमीश किन्नरगणास्तवानुगा दितिजेन विष्टिममुनानुकामा दितिजेन विष्टिममुनानुकारिताः भवता हरे सवृजिनो वसादितो नरसिंहनाद विभवाय नो भव विष्णुपार्षदावुतुः अद्वैतद्धरि नररूपमद्भुतं ते दुष्टं नः शरणद सर्वलोकशर्म सोऽयं ते विधिकर ईश विप्रशप्त तस्येदं निधनमनुग्रहाय विद्मः इति श्रीमद्भागवते महापुराणे सप्तमस्कन्धे प्रह्लादानुचरिते दैत्यवधे श्रीनृसिंहस्तोत्रं सम्पूर्णम्। ओम नृसिंहस्तोत्रं రెండవ భాగం। ओम कुंदेन्दु शंखवर्ण कृतयुग भगवान् पद्मपुष्प प्रदाता त्रेतायां कांचनाभः पुनरपि समये द्वापरे रक्तवर्णः शंखे संप्राप्त काले कलियुग समये नीलमेघश्च नाभौ प्रज्योत सृष्टिकर्ता परबल मदनः पातु मां नारसिंहा नासाग्रं पीनगण्डं परबलमदनं बद्धकेयूरहारं वज्रं दंष्ट्राकराळं परिमितगणनः कोटिसूर्याग्नितेजः गाम्भीर्यं पिङ्गलाक्षं भ्रुकुटितटमुखं केशकेशार्धभागं वन्दे भीमाट्टहासं त्रिभुवनविजयः पातु मां नारसिंहः पादद्वन्द्वं दरित्र्यां पटुतर विपुलं मेरुमध्याह्नसेतुं नाभिं ब्रह्माण्डसिन्धो हृदयमभिमुखं भूतविध्वंसनेतः अहुश्चक्रन्तस्य बाहुं पुलिशनखमुखं चन्द्रसूर्याग्निनेत्रं वक्त्रं वक्नस्य
विद्वत्सुरगण विनुतः पातु मां नारसिंह घोरं भीमं महोग्रं स्फटिककुटिलता भीमपालं पलाक्षं ऊर्ध्वं केशं प्रलयशशिमुखं वज्रदंष्ट्राकराळं द्वात्रिंशद्बाहुयुगं युग्मं परिखगदाशूलपाशाग्निधारं वन्दे भीमाट्टहासं नखगुणविजयः पातु मां नारसिंहम् गोखण्डं दारुणान्तं वनवर विटपीडिण्डिडिण्डोटडिम्बं डिम्भं डिम्भं डिडिम्भ डिडिम्भं दहमपि दहमः झुं झुं प्रझुं प्रझं प्रेस्तु झुं झं प्रै तुल्यस्तुल्य तुल्यस्तुल्यस्तु तुल्य त्रिमघ घुमघुमां कुङ्कुमां कुङ्कुमाङ्गं इत्येवं नारसिंहं वदति ककुवतः पातु मां नारसिंहः भो भुजङ्ग मकर करकर मकर करकर प्रज्वलज्वालमालं कज्यन्तं कज्यकज्यं खज खज खजितं खज्जकज्जयन्तं भूभागं भोगभागं गग गग गह गहनं कद्रुमदृच्यकण्ठं कद्रुमदृच्यकण्ठं स्वच्छं पुच्छं सुगच्छं स्वचितहितकरा पातु मां नारसिंहः झुं झुं झुंकारकारं जटिमटि जननं जानुरूपं जकारं हं हं हंसस्वरूपं हायशतककुभं अट्टहासं विवेशं वं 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 वायुवेगं सुरवरविनुतं वामनाक्षं सुरेशं लं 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 लालिताक्षं नखगुणविजयः पातु मां नारसिंहः यं दृष्ट्वा नारसिंहं विकृतनखमुखां तीक्ष्णदंष्ट्राकराळं पिङ्गाक्षं स्निग्धवर्णं जितवपुसदृशः कुचिताग्रोग्रतेजाः भीतामी दानवेन्द्राः सुरभयविनुतिः शक्तिनिर्मुक्तहस्तं नासास्यं किं किमेतं क्षं वितजनकजः पातु मां नारसिंहः श्रीवत्साङ्कं त्रिनेत्रं शशिधरधवलं चक्रहस्तं सुरेशं वेदांगं वेदनादं विनुततनुविदं वेदरूपं स्वरूपं हों हों होंकारकारं हुतवहनयनं प्रज्वलज्वालपालं क्षं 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 बीजरूपं नरहरिविनुतः पातु मां नारसिंहः अहो वीर्यमहो शौर्यं महाबलपराक्रमं नारसिंहं महादेवं अहो महाबलं ज्वालाहो बल मालोलक्रोडकारञ्ज भार्गवं योगानन्दश्चक्रवट पावनानवमूर्तयः श्रीमन्नृसिंहविभवे गरुडध्वजाय तापत्रयोपशमनाय भौषदाय कृष्णादिवृश्चिकजलाग्निभुजङ्गरोग क्लेशव्ययाय हरये गुरवे नमस्ते इति नृसिंहस्तोत्रं सम्पूर्णम् श्री नृसिंहस्तोत्रं मूढवभागम् अद्य करिष्ये नमः रामसत्कविकृतं श्रीरमाकुचाग्रभासि कुङ्कुमाङ्कितो रसं तापराङ्घ्रिरारसं सदा दया सुधारसं कुन्दशुभ्रशारदारविन्दचन्द्रसुन्दरं सिंहशैलमन्दिरं नृसिंहदेवमाश्रये पापपाशमोचनं विरोचनेन्दुलोचनं पाललोचनादिदेव सन्नुतं महोन्नतं शेषतल्पशायिनं मनोरथप्रदायिनं सिंहशैलमन्दिरं नृसिंहदेवमाश्रये सञ्चरस्सटा जटाभिरुन्नवेगमण्डलं
भैरवारवाटहासभेदिदामि गोधरं दीनलोकसादरं धराभरं जटाधरं सिंहशैलमन्दिरं नृसिंहदेवमाश्रये शाकिनी पिशाचि घोरडाकिनी भयङ्करं ब्रह्मरक्षसंव्यधातयङ्करं शिवङ्करं देवतासुरुत्तमं दिवाकरं सुधाकरं सिंहशैलमन्दिरं नृसिंहदेवमाश्रये मत्स्यकूर्मक्रोढनारसिंहवामनाकृतिं भार्गवं रघुद्वहं प्रलम्बगर्पुरापहम् बुद्धकल्कि विग्रहं जगद्विरोधि निग्रहं सिंहशैलमन्दिरं सिंहदेवमाश्रये दारुणीव धूमणि गृहीतपादपल्लवं नन्दगोष्ट्रवल्लवी सती मनोज्ञवल्लभं मायिनां विशारदं भवाम्बुराधिपारदं सिंहशैलमन्दिरं नृसिंहदेवमाश्रये मोहतापहारिणं गदारदङ्गधारिणं श्रीमनोविहारिणं विदेहदोर्निवारिणं दानवेन्द्रवैरिणं तपोधनेष्टकारिणं सिंहशैलमन्दिरं नृसिंहदेवमाश्रये रामसत्कविप्रणीतमेतदस्तकाशिवं देवसारसङ्ग्रहं महोग्रपातकान्तकं जल्पितं निरन्तरं समस्तकामपूरकं सिंहशैलमन्दिरं नृसिंहदेवमाश्रये इति रामसत्कविकृतश्रीनृसिंहस्तकस्तोत्रं सम्पूर्णम्। श्रीनृसिंहस्तोत्रम् ब्रह्मकृत नृसिंहस्तोत्रम् अद्य करिष्ये नमः। ब्रह्म उवाच भवानक्षरमव्यक्तमचिन्त्यं गुह्यमुत्तमं कूटस्थमकृतं कर्तृ सनातनमयमनामयम् ॐ साङ्ख्ययोगे च या बुद्धिस्तत्त्वार्थपरिनिष्ठिता तां भवान् वेदविद्यात्मा पुरुषस्याश्वतो ध्रुवः त्वं व्यक्तश्च तथा व्यक्तस्तत्त्वस्तत्त्वतः सर्वमिदं जगत् भवन्मया वयं देवा भवानात्मा भवान् प्रभुः चतुर्विभक्तमूर्तिस्त्वं सर्वलोकविभुर्गुरुः चतुर्युगसहस्रेण सर्वलोकान्तकान्तकः प्रतिष्ठा सर्वभूतानामनन्तबलपौरुषः कपिलप्रभृतीनां च यतीनां परमागतिः अनादिमध्यनिधनः सर्वात्मा पुरुषोत्तमः कष्टात्वं त्वं च संहर्ता त्वमेको लोकभावनः भवान् ब्रह्मा च रुद्रश्च महेन्द्रो वरुणो यमः भवान् कर्ता विकर्ता च लोकानां प्रभुरव्ययः परां च सिद्धिं परमं च देवं परं च मन्त्रं परमं मनश्च परं च धर्मं परमं यशश्च त्वामाहुरग्र्यं पुरुषं पुराणं परं च सत्यं परमं भविष्य परं पवित्रं परमं च मार्गं परं च होत्रं परमं च यज्ञं त्वामाहुरग्र्यं पुरुषं पुराणं परं शरीरं परमं च धाम परं च योगं परमं च वाणीं परं रहस्यं परमां गतिं च त्वामाहुरग्र्यं पुरुषं पुराणं परं पुरस्यापि परं च यत्परं परं परस्यापि परं च देवं परं परस्यापि परं प्रभुं च त्वामाहुरग्र्यं पुरुषं पुराणं परं परस्यापि परं प्रधानं परं परस्यापि परं च तत्त्वं परं परस्यापि परं च दाता त्वामाहुरग्र्यं पुरुषं पुराणं परं परस्यापि परं रहस्यं परं परस्यापि परं परं यत् परं परस्यापि परं तपो यत् त्वामाहुरग्र्यं पुरुषं पुराणं परं परस्यापि परं परायणं परं च गुह्यं च परं च धामं परं च योगं परमं प्रभुत्वं त्वामाहुरग्र्यं पुरुषं पुराणम् इति श्रीहरिवंशे भविष्यपर्वणि सप्तचत्वारिंशोऽध्याये ब्रह्मकृत श्रीनरसिंहस्तोत्रं सम्पूर्णम्।
శ్రీ వాసుదేవానంద సరస్వతే కృతం శ్రీ నృసింహ స్తోత్రం ఐదో భాగం అధ్యగరిష్యే నమః. జయ జయ భజహారిణ్ భక్త చిత్తాబ్దచారిణ్ జయ జయ నయచారిణ్ తృప్తమత్తారిమోరిణ్ జయ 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 శాలిన్ పాయిన శూరసింహ జయ జయ దయాద్రత్రాయిన శ్రీ నృసింహ. असुर समर धीरस्त्वं महात्मा महात्मासि जिष्णु अमर अमर विसर वीरस्त्वं परात्मासि विष्णु सदय हृदय गोप्ता त्वन्न चान्यो विमोह जय जय दय दय दत्रायिन श्री नृसिंह. करतरनकरास्त्रं स्वारिहत्यै विदक्षे परतर वरहस्तं स्वावनायैव दक्षे भवभयभयकर्ता को परास्त्वाद्यवाह जय जय दय दय दययार्द्रात्राहिन श्री नृसिंह. असुरकुल बलारि श्रेष्ठ चेतस्तमोरि सकल खल बलारिस्त्वं स्वभक्तारि वैरी त्वजित शयिन दृक् सत्पक्षपातेन चेहा जय जय दयाद्रत्रायिन श्रूण श्री नृसिंह. सकल सुरबलारि पाणिम प्राणिमात्रपकारी तव भजक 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 वरारी वरारी धर्म विध्वंसकारी. सुरवर वर दृप्त सोप्यरिष्टे हतोह जय जय दयाद्रत्रायिन श्री नृसिंह. दहनाद होब्दि पातनाद गरत गरदानाद भृगुपातनादपि निज भक्त इहावितो यथा नरसिंहापि सदा वस्नस्तधा निज भृत्य विभाजितं मितं खलु कर्तृं त्वमृतं दयाकर प्रकटीकृत मिद्ममध्यतो निज रूपं नारसिंहरीश्वर नाराधनं न हवनं न तपो जपो वा तीर्थं व्रतं न चकृतं श्रवणादिनो वा सेवा कुटुम्बभरणाय कृतादिदीना दीनाट्टिहं नरहरे अगहरे हरो इति श्रीमत्परमहंस परिव्राजकाचार्य श्री वासुदेवानंद सरस्वती विरचितं श्री नरसिंहस्तोत्रं सम्पूर्णम्. श्री नृसिंहस्तोत्रं नारकाकृतं. नारकावुतुः. ओम नमो भगवते तस्मै केशवाय महात्मने यन्नाम कीर्तनात् सद्यो नरकाग्नि प्रशाम्यति. भक्तप्रियाय देवाय परस्मै हरये नमः. लोकनाथाय शान्ताय यज्ञेशायादिमूर्तये अनन्ताय प्रमेयाय नरसिंहाय ते नमः. नारायणाय गुरवे शङ्खचक्रगदाभृते भद्रगदाभृते वेदप्रियाय महते विक्रमाय नमो नमः. वराहाय प्रतर्क्याय वेदांगाय महीभृते नमो ज्योतिमते नित्यं. ब्राह्मणाय नमो नमः. वामनाय बहुज्ञाय वेदांगधारिणे बलिबंधन दक्षाय वेदपालाय ते नमः. विष्णवे सुरनाथाय व्यापिने परमात्मने चतुर्भुजाय शुद्धाय शुद्धद्रव्याय ते नमः. यामदज्ञाय रामाय दुष्टक्षत्रान्तकारिणे रामाय रावणान्ताय नमस्तुभ्यं महात्मने. अस्मान् गोविन्द भूतिगन्धान् नमोऽस्तुते. इति श्री नृसिंहपुराणे अष्टमोऽध्याये नारकाकृत श्री नृसिंहस्तोत्रं सम्पूर्णम्. ओम श्री मट्टपल्ली नृसिंहाष्टकं अद्यगरिष्ये नमः. प्रह्लादवरदं श्रेष्ठं राज्यलक्ष्मा समन्वितं पुत्रार्थं प्रार्थये देवं
मट्टपल्याधिपं हरिं भरद्वाज हृदयान्ते वासिनं वासवानुजम् पुत्रार्थं प्रार्थये देवं मट्टपल्याधिपं हरिं शुश्रोम्या पूजितं नित्यं सर्वकामसुखं हरिं पुत्रार्थं प्रार्थये देवं मट्टपल्याधिपं हरिं महायज्ञस्वरूपं तं गुहाया नित्यवासिनं पुत्रार्थं प्रार्थये देवं मट्टपल्याधिपं हरिं कृष्णातीरविहारं तं कृष्णारक्षितवान् स्वयं पुत्रार्थं प्रार्थये देवं मट्टपल्याधिपं हरिं यममोहितक्षेत्रेऽस्मिन् नित्यवासप्रियं परं पुत्रार्थं प्रार्थये देवं मट्टपल्याधिपं हरिं चक्रिणापूजितं सम्यक् चक्रिणं सर्वतोमुखं पुत्रार्थं प्रार्थये देवं मट्टपल्याधिपं हरिं योगानन्दं नित्यानन्दं निगमागमसेवितं पुत्रार्थं प्रार्थये देवं मट्टपल्याधिपं हरिं श्रीनृसिंह हृदि ज्ञात्वा मुक्कुर्नृहरिणा कृतं ये पठन्त्यष्टकं नित्यम् इष्टप्राप्तिर्भविष्यति इति मुक्कुरुलक्ष्मीनृसिंहस्वामिनानुग्रहीत पुत्रप्राप्तिकरं नाम मट्टपल्लिनृसिंहाष्टकं सम्पूर्णं श्रीमट्टपल्लिनृसिंहाष्टकम् अष्टमश्रीनृसिंहाष्टकमङ्गलाष्टकं अद्य नमः मट्टपल्लिनिवासाय मधुरानन्दरूपिणे महायज्ञस्वरूपाय श्रीनृसिंहाय मङ्गलं कृष्णवेणीतटस्थाय सर्वाभीष्टप्रदायिने प्रह्लाद प्रियरूपाय श्रीनृसिंहाय मङ्गलं करकत्तस्थिताय धीराय गम्भीराय महात्मने सर्वारिष्टविनाशाय श्रीनृसिंहाय मङ्गलं ऋग्यजुस्सामरूपाय मन्त्रारूढाय धीमते ऋतानां कल्पवृक्षाय श्रीनृसिंहाय मङ्गलं गुहाशयाय गुह्याय गुह्यविद्यास्वरूपिणे गुहरान्ते विहाराय श्रीनृसिंहाय मङ्गलं श्रीपल्यद्रिमध्यस्थाय यधये मधुराय च सुखप्रदाय देवाय श्रीनृसिंहाय मङ्गलं तापनीय रहस्याय तापत्रय विनाशिने नतानां पारिजाताय श्रीनृसिंहाय मङ्गलं राज्यलक्ष्म्या समेताय रागद्वेष विनाशिने मट्टपल्लिनिवासाय श्रीनृसिंहाय मङ्गलं मुक्कोर्नृसिंहदासेन प्रोक्तं मङ्गलमद्भुतं यः पठेत् श्रद्धया भक्त्या सर्वपापैर्मुच्यते इति श्री मुक्कूर् लक्ष्मी नरसिंहस्वामिनानुग्रहीत श्रीमट्टपल्लिनृसिंहमङ्गलाष्टकं सम्पूर्णम् ओं नृसिंहदेवाय नमः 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 श्री नृसिंहद्वादशनामस्तोत्रमध्यगरिष्ये नमः अस्य श्री नृसिंह द्वादशनामस्तोत्रमहामन्त्रस्य वेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीलक्ष्मी नृसिंहो देवता श्रीलक्ष्मी नृसिंह प्रीत्यर्थे जपे विनियोगः प्रथमं तु महोज्वालो द्वितीयं तु उग्रकेसरी तृतीयं वज्रदंष्ट्रश्च चतुर्थं तु विशारदः पंचमं नारसिंहश्च षष्ठः कश्यपमत्तरः सप्तमो यातु हन्ता च अष्टमो देववल्लभः ततः प्रह्लादवरदो दशमोऽनन्तकः हस्तकः एकादशो महारुद्रः द्वादशो दारुणस्तदा द्वादशैतानि नामानि नृसिंहस्य महात्मनः मन्त्रराज इति प्रोक्तं सर्वपापविनाशनं क्षयापस्मारकुष्ठादि तापज्वरनिवारणं राजद्वारे महाघोरे संग्रामे च जलान्तरे गिरिगह्वारकारण्ये व्याघ्रथोरामयादिषु रणे च मरणे चैव शमदं परमं शुभं शतमावर्तयेद्यस्तु मुच्यते व्याधिबन्धनात् आवर्तयन् सहस्रं तु लभते वाञ्छितं फलम् इति श्रीनृसिंहद्वादशनामस्तोत्रं सम्पूर्णम् श्रीनृसिंहदेवतायै
నమో. ఓం శ్రీ లక్ష్మీ నృసింహదేవతాయ నమో. లోకా సమస్తా సుఖినో భవంతు. లోకా సమస్తా సుఖినో భవంతు. లోకా సమస్తా సుఖినో భవంతు. ఓం శాంతి శాంతి శాంతి. స్వస్తి. ఈ నృసింహ స్తోత్రాలను ఉదయం మధ్యాహ్నం సాయంత్రం వింటూ ఉన్నట్టయితే ఆయురారోగ్య ఐశ్వర్యాభివృద్ధి కలుగుతుంది, సర్వకార్య దిగ్విజయం కలుగుతుంది. భయం అనేది లేకుండా ఆ లక్ష్మీ నృసింహస్వామి మీ మీ ఎడల అనుగ్రహించి ఆశీర్వదించి మీ సదనంలో దేదీప్యమానంగా ఆయురారోగ్య ఐశ్వర్యాలతో వెల్లివిరిసేటట్లుగా అనుగ్రహించమని ఆ స్వామిని వేడుకుంటూ, నేను నిమిత్త మాత్రుని. ఆ లక్ష్మీ నరసింహస్వామి అనుగ్రహం ఉంటేనే ఈ శనివారం రోజు మీకు నేను అది వినిపించగలిగాను. కాబట్టి నేను నిమిత్త మాత్రుని. అంతా శ్రీ లక్ష్మీ నరసింహస్వామిని నమః. ఓ బాల్యాద్రి లక్ష్మీ నరసింహస్వామిని నమః. స్వస్తి. శుభం భూయాత్.